हम अर्चना मिश्रा सब गोटेके प्रणाम करै छी आ चौरचन पाबनिके सब गोटेके बहुत बहुत बधाई आ शुभकामना। चौरचन पाबनिमे जाहि मंत्रके संग हाथमे फल, दही, पकवान फलादिसँ परिपूर्ण डाली लऽ कऽ चंद्रमाके दर्शन कयल जाइ छनि आ हाथ उठायल जाइ छनि, हम वएह मंत्र दऽ रहल छी, संगे ही प्रार्थना मंत्र सेहो दऽ रहल छी। सिंहः प्रसेनमवधीत सिंहो जाम्बवता हतः सुकुमारकमा रोदिस्तव ह्येषः स्यमन्तकः। नमः शुभ्रांशवे तुभ्यं द्विजराजाय ते नमः रोहिणीपतये तुभ्यं लक्ष्मीभ्रात्रे नमोऽस्तु ते। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं भक्त्या शम्भोर्मुकुटभूषणम्। मृगाङ्करोहिणीनाथ शम्भोः शिरसि भूषण व्रतं सम्पूर्णतां यातु सौभाग्यं च प्रयच्छ मे। रूपं देहि यशो देहि भाग्यं भगवन् देहि मे पुत्रान् देहि धनं देहि सर्वान् कामान् प्रदेहि मे।